மூன்றாவது முறையாக பிரதமரான பின் முதன்முறையாக தனது சொந்த தொகுதியான வாரணாசிக்கு பிரதமர் நரேந்திர மோடி சென்றார். வாரணாசி தசஸ்வமேத படித்துறையில் கங்கைக்கு ஆரத்தி எடுத்து பிரதமர் நரேந்திர மோடி வழிபட்டு வருகிறார். अम्बे अम्बिकेऽम्बालिकेन मानयति कस्सना सा सस्यस्वागः सुभद्रिकां कम्पिलवासिनीं ध्यायि ध्यानं समर्पयामि। श्रीगणेशाम्बिकाभ्यां नमः। मातेश्वरि गङ्गा देवी पूजनम् अथ ध्यानम्। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निहम आरारदिक्यम ज्वालामालिन्यै नमः। ह्रीं रत्नेश्वर्यै नमः। शरभोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि। ओम।